यत्कान्तिं पंकजानां न हरति कुरुते प्रत्युतातीव रम्यां नोधत्ते तारकाभां तिरयति नितरामाशु यन्नित्यमेव कर्तुं नालं निमेषं दिवसमपि परं यत्तदेकं त्रिलोक्याः चक्षुः सामान्य चक्षुर्विसदृशमघभिर्भास्वतस्तान्महोवः क्ष्मां क्षेपीयः क्षपाम्भशिशिरतरजलस्पर्शतर्षादृतेव द्रागाशानेतुमाशाद्विरदकरसरः पुष्कराणीव बोधम् प्रातः प्रोल्लङ्घ्य विष्णोः पदमपि घृणयेवातिवेगाद्दवीयस्युद्दामं द्योतमानादहतु दिनपतेर्दुर्निमित्तं द्युतिर्वः नोकल्पापाय वायोरदयरयदलक्ष्माधरस्यापि गम्या गाढोद्गीर्णोज्ज्वलश्रीरहनिनरहिता नोतमः कज्जलेन प्राप्तोत्पत्तिः पतङ्गान्न पुनरुपगता मोषमुष्णत्विषोवः वर्तिः सैवान्यरूपा सुखयतु निखिलद्वीपदीपस्य दीप्तिः निःशेषाशावपूरप्रवणगुरुगुणश्लाघनीयस्वरूपा पर्याप्तं नोदयादौ दिनगमसमयोपप्लवेऽप्युन्नतैव अत्यन्तं ज्ञानभिज्ञा क्षणमपि तमसा साकमेकत्र वस्तुं ब्रध्नस्येद्धा रुचिर्वो रुचिरिव रुचितस्याप्तये वस्तुनोऽस्तु बिभ्राणः शक्तिमाशु प्रशमितबलवत्तारकौर्जित्य गुर्वीं कुर्वाणो लीलयाधः शिखिनमपि लसच्चन्द्रकान्तावभासम् आदध्यादन्धकारे रतिमतिशयिनीमावहन् वीक्षणानां बालो लक्ष्मीमपारामपर इव गुहो हर्पते रातपोवहा ज्योत्स्नांशाकर्षपाण्डुद्युतितिमिरमशीशेषकल्माषमीषजृम्भोद्भूतेन पिङ्गं सरसिजरजसा सन्ध्यया शोणशोचिः प्रातः प्रारम्भकाले सकलमपि जगच्चित्रमुन्मीलयन्ति कान्तिस्तीक्ष्णत्विषोक्ष्णां मुदमुपनयता तूलिके वा तुलां वहा आयान्ति किं सुमेरोः सरणिररुणिता पाद्मरागैः परागैः आहोस्वित् स्वस्य माहारजनविरचिता वैजयन्ती रथस्य माञ्जिष्ठी प्रष्ठवाहावलिविधुतशिरश्चामरालीनुलोकैः आशङ्क्यालोकितैवं सवितुरघनुदे स्तात्प्रभातप्रभावः ध्वान्तध्वंसं विधत्तेन तपति रुचिमन्नातिरूपं व्यनक्ति न्यक्त्वं नीत्वापि नक्तं न वितरति तरां तावदन्हस्पृशं व्यः सप्रातर्मा विरंसीदसकलपटिमा पूरयन्युष्मदाशाम् आशाकाशावकाशावतरणतरुणप्रक्रमोऽर्कप्रकाशः तीव्रं निर्वाणहेतुर्यदपि च विपुलं यत्प्रकर्षेण चाणु प्रत्यक्षं यत्परोक्षं यदिह यदपरं नश्वरं शाश्वतं च यत्सर्वस्य प्रसिद्धं जगति कतिपये योगिनो यद्विदन्ति ज्योतिस्तद्विप्रकारं सवितुरवतु वो बाह्यमाभ्यन्तरं च रत्नानां मण्डनाय प्रभवति नियतोद्देशलब्धावकाशं वह्नेर्दार्वादिदग्धुं निजजडिमतया कर्तुमानन्दमिन्दोः यत्तु त्रैलोक्यभूषाविधिरघदहनं ह्लादिवृष्ट्याशु तद्वो बाहुल्योत्पाद्यकार्याधिकतरमवतादेकमेवार्कतेजः।